इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। श्रीधः इति श्रियं ददाति इति श्रीधः। सर्वत्र श्रीञ् धातोः क्विप् प्रत्यये श्रीः इति शब्दो भवति। परमानन्दलक्षणा परम ऐश्वर्यस्वरूपा या श्रीः लक्ष्मीः ऐश्वर्यरूपिणी देवता तां श्रियं भक्तेभ्यो ददाति, भक्तान् श्रीमतः करोति भगवान् इति श्रीधः। दाञ् धातोः कः कप् प्रत्ययः श्रीदाय नमः। अतः परं श्रीशः श्रियः ईशः श्रीशः ईश धातोः कप् प्रत्यये ईशः इति शब्दः। श्रियः ईशः श्रीशः श्रीपतिः इत्यर्थः। श्रीशाय नमः। अनन्तरं श्रीनिवासः श्रियः निवासः श्रीनिवासः नि उपसर्गपूर्वकात् वसधातोः घञ् प्रत्यये निवासः इति श्रियः निवासः इति वा श्रीमत्सु निवासः अस्य इति वा श्रीनिवासः। यः भगवान् श्रीमतां सकाशे तिष्ठति सः श्रीनिवासः इति वा द्विधा योजयितुं शक्यते, अर्थवर्णनं कर्तुं शक्यते। श्रीनिवासाय नमः। तत्र श्रीषु इत्यस्य श्रीषु निवासः अस्य इति श्रीनिवासः इति वक्तव्यं। तदानीं श्रीशब्देन श्रीमन्तः लक्षणया उच्यन्ते इति वक्तव्यं। किञ्चित् क्लिष्टकल्पना भवति, तदपेक्षया श्रियः निवासः श्रीनिवासः इत्येव उचितम्। अनन्तरं श्रीनिधिः इति श्रियः निधीयन्ते इति श्रीनिधिः श्रियः निधीयन्ते अस्मिन् इति श्रीनिधिः। अखिलाः श्रियः सर्वाः श्रियः निधीयन्ते इति श्रीनिधिः। नि उपसर्गपूर्वक धान्य धातोः किप् प्रत्यये निधि शब्दः लभ्यते। श्रियः निधिः श्रीनिधिः इति वा वक्तव्यं। श्रीनिधये नमः। श्रीविभावनः इति तदनन्तरं वि उपसर्गपूर्वकात् भूधातोः म्यन्तं कृत्वा कर्तरि ल्युट् प्रत्यये कृते विभावनः इति लभ्यते। विभावयति इति विभावनः। विभावयति इत्यस्य उत्पादयति जनयति इत्यर्थः। तर्हि श्रियं विभावयति सर्वेषां भूतानां विविधाः श्रियः विभावयति उत्पादयति इति श्रीविभावनः इति भगवतः स्तुतिः। श्रीविभावनाय नमः। श्रीधरः इति ततः परं धृञ् धातोः अच् प्रत्यये धरशब्दः। श्रियः वक्षसा धरः श्रीधरः। श्रियः लक्ष्म्याः यः धरः श्रीधरः वक्षसा धरः वक्षसा धरति इति धरः श्रीधरः। श्रीधराय नमः। श्रीकरः श्रियं करोति भक्तानां कृते ये कीर्तयन्ति ये स्तुवन्ति पूजयन्ति अर्चयन्ति स्मरन्ति तेभ्यः भक्तेभ्यः श्रियं करोति इति श्रीकरः। कृञ् धातोः टप् प्रत्ययः श्रीकराय नमः। श्रेयः इति ततः परम् अतिशयेन प्रशस्यः इत्यर्थः। मोक्ष एव श्रेयशब्देन वक्तुं शक्यते। स च मोक्षः परब्रह्मणः स्वरूपमेव इति कृत्वा श्रेयशब्देन भगवान् स्तूयते इति वक्तुं शक्यते। श्रेयश्च प्रेयश्च मनुष्यमेतः इत्यादौ हितम् इत्यर्थे आत्यन्तिकं हितम् इत्यर्थे श्रेयशब्दः श्रुतौ प्रयुक्तः वर्तते। तर्हि तदेव श्रेयः भगवतः स्वरूपम् इत्यभिप्रायेण श्रेयशब्देन भगवान् स्तूयते। श्रेयसे नमः। अनन्तरं श्रीमान् श्रीः अस्य अस्ति इति श्रीमान् मतु प्रत्ययः। श्रीः पराशक्तिः अस्य अस्ति इति भगवान् श्रीमान् इत्युच्यते। श्रीमते नमः। लोकत्रयाश्रयः इति तदनन्तरं लोकत्रयस्य आश्रयः लोकत्रयाश्रयः तावदेव वक्तव्यमस्ति। लोकानां त्रयं लोकत्रयं। लोकानां संख्या अनेकथा वर्ण्यते। पुराणेषु
अपि अनेकरूपा अनेकविधाः वर्णनाः उपलभ्यन्ते उपनिषत्स्वपि अनेकधा विभागः उपलभ्यते तत्र प्रायेण संक्षेपेण यदा वदामः त्रैलोक्यम् इति व्यवहारः अस्ति अधोलोकाः ऊर्ध्वलोकाः मध्यलोकाः इति त्रैलोक्यं लोकानां त्रयं लोकत्रयम् इति विग्रहः लोकृदर्शने इति कश्चित् धातुः तस्मात् धातोः अधिकरणे घञि प्रत्यये लोकः इति शब्दः लोक्यते अस्मिन् सर्वमिति लोकः शरीरमपि लोकशब्देन तदा तदा व्यवह्रियते त्रयः इति तरबन्धशब्दः लोकानां त्रयं लोकत्रयं लोकत्रयस्य आश्रयः श्रीञ् धातोः अधिकरणे अधिकरणार्थे अच् प्रत्ययः आश्रयः आ इति उपसर्गः आश्रयः इति भवति लोकत्रयाश्रयाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्